कलाभ्यां चूडालङ्कृत शशिकलाभ्याम् निजतपःफलाभ्यां भक्तेषु प्रकटितफलाभ्याम् भवतु मे शिवाभ्यामस्तोक त्रिभुवन शिवाभ्याम् हृदि पुनर्भवाभ्यामानन्दपुरधनुर्भवाभ्याम् न तिरियं नमस्ते नमस्ते महादेव शम्भो नमस्ते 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 दयापूर्ण सिन्धो नमस्ते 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 प्रसन्नात्मबन्धो नमस्ते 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 महेश। सस्वच्छ्रीगिरिमूर्धनि त्रिजगतां रक्षाकृतिं लक्षिताम् साक्षादक्षत।